తదేక దృష్టితో ఒకరితో ఒకరు మాట్లాడుకోకుండా అమ్మవారిని స్వామివారిని చూస్తూ అర్చకుల వారు కైంకర్యం చేసేటువంటి కార్యక్రమాన్ని మనస్సులోనే అనుభూతి చెందుతూ ప్రశాంతముగా చూస్తూ తరించండి. మేము సంకల్పం చెప్తాము. ఆ సంకల్పం చెప్పినప్పుడు మీ యొక్క గోత్రనామములు, మీకు కావలసినటువంటి వారి యొక్క గోత్రనామములు కూడా మనస్సులోనే సంకల్పించుకొని మీ యొక్క కోరిన కోరికలు నెరవేర్చుకునేందుకు అమ్మవారిని ప్రార్థించండి. హరి ఓం శుక్లాంబరధరం విష్ణుం ద్విజవర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సర్వవిఘ్నోపశాంతయే యశద్వరదవక్తాక్షపారిసజ్జాపరిష్యతం విఘ్నం నిఘ్నం చ తదతం విశ్వక్షేణం సమాక్షయే. గోవింద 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 అద్య శ్రీ భగవతో మహాపురుషస్య ఆద్య బ్రహ్మణా విజయప్రాప్తే శ్వేతవరాహ కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబోద్వీపే భక్తవర్షే భక్తఖండే మేరోః అశ్విన్నవర్తమానే వ్యవహారకే చాంద్రమానేన ప్రభవాది సత్య సంవత్సరాణాం మధ్యే శ్రీ క్రోధీనామ సంవత్సరే దక్షిణాయనే గ్రీష్మ ఋతు ఆషాఢమాసే శుక్లపక్షే ఏకాదశ్యాయాం వాసరః వాసరస్తు సౌమ్యవాసరస్తాయాం శుభనక్షత్ర అనురాధా నక్షత్రయుక్తాయాం శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విజేతన విశిష్టాయాం అస్యాం శుభతిథౌ శ్రీ భగవతాజ్ఞాయ భగవత్కైంకర్యరూపం శ్రీమన్నారాయణ ప్రీత్యర్థం శ్రీ భోగశ్రీనివాసమేత శ్రీ పద్మావతీ దివ్యశ్రీ చరణారవిందయోః రాజరాష్ట్ర అభివృద్ధ్యర్థం లోకక్షేమాభివృద్ధ్యర్థం సర్వేషాం మహాజనానాం క్షేమశ్రీరవీర్య విజాయిరారోగ్య అష్ట ఐశ్వర్యాభివృద్ధ్యర్థం ధర్మార్థకామమోక్ష చతుర్బిలబల పురుషార్థసిద్ధ్యర్థం ఇష్టకామ్యార్థసిద్ధ్యర్థం మనోవాంఛదాబలపున్నబలసిద్ధ్యర్థం రాజద్వారీ సర్వకార్యానుకూలసిద్ధ్యర్థం శ్రీపద్మావతీ పరిపూర్ణకటాక్షసిద్ధ్యర్థం శ్రీపద్మావతీ దివ్యశ్రీచరణారవిందయోః ప్రాతకాల కళ్యాణోత్సవాంగ ఆచార్యముఖేన కారయిష్యే.
दर्शने यः पोता स पुनातु मा पुनन्तु मादेव जनाः पुनन्तु मनवोधिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यत् अग्ने कृत्वा क्रतु गुम्रणो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे भाभ्याम् देवसवितः पवित्रेण समेन च इदम् ब्रह्म पुनेमहे वैश्वदेवी पुनति देव्यागात् यस्यै भक्वेस्तनवो वेदभ्रष्टाः तया मदन्तसुतमाद्येषु वयज्ञस्यामपदयोरयेणाम् वैश्वानरो रश्मिभिर्मा पुनातो पादप्राणेन शिरोवयोः या वा पृथिवी पयसा पयोभिः ऋतावरे यज्ञे मा पुनीताम् बृहद्भिः सवितस्त्रभिः परिशिष्टैर्देवमन्मभिः अग्नदक्षैः पुनाहि मा येन देवा अपुनता येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदम् ब्रह्म पुनीमहे यः पावमानेरध्येते ऋषिभिः सम्भृतकम् रसम् सर्वगम् सपूतमश्नाति स्वदितम् मातरिश्वना पावमानेर्यो अध्येते ऋषिभिः सम्भृतकम् रसम् तस्मै सरस्वती दुहे क्षीरकम् सर्पिर्मधोदकम् पावमाने स्वस्तयनेः सुदुगाहि पयस्वतेः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतकम् हितम् पावमानेर्दिशन्तु नः इमम् लोकमतो अमुम् नामान् समर्धयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्तयनेः सुदुगाहि घृतश्रुतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतकम् हितम् येन देवाः पवित्रेण आत्मानम् पुनते सदा तेन सहस्रधारेण पावमान्य पुनन्तु मा प्राजापत्यम् पवित्रम् शतोऽद्यामगम् हिरण्मयम् तेन ब्रह्मविदो वयम् पोतम् ब्रह्म पुनेमहे इन्द्रसुनीते सहमापुनादो सोमस्वस्त्यावरुण समेच्य यमो राजा प्रवृणाभिः पुनादो मा जातवेदामोर्जयन्त्या पुनादो भूर्भुवस्सुवः संयोरावृणेमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वजगातुभेषजम् षण्णास्तद्विपदे षण्चतुष्पदे ॐ शान्ति शान्ति शान्तिः अग्निर्मोर्धादिवद्गतत्पदः पृथिव्या अयम् अपाग्निरताग्निस्य जन्मदे अयमग्न्यः सहस्रेण वाजस्य शतिनस्पतेः मोर्धा कवेरायेण त्वामग्ने पुष्कारादध्यथार्वानिरमन्थता मोर्ध्ना विश्वस्य वागताः भवो यज्ञस्य रजसश्च नेता यत्राणि स च शिवभे दिविमोर्धानन्ददिशे स्वर्षान् त्यक्त्वामग्ने चकृषे हव्यवाहम् अबोऽध्यग्ने समेधा जनानाम् प्रदेदेन मे वायते मुषासम् यह्वा एव प्रभयामुज्जिहाना प्रभानवस्य स्रतेन कवच्छा अवोजामकवये मेध्याय वच वन्दारो वृषभाय वृष्णे गवेष्ठिरो नमसास्त्वामामग्नो दिवे वरुक्मम भुव्यञ्चामश्रेत् अयमिह प्राथमोधाय धातृभरोधाय ज्येष्ठोद्धरेष्वेड्याः यमप्नावानो भृगावो विरुचुर्वणेषु चित्रम् विभ्वं विषवेशे जनस्य गोपा जनेष्टजाग्रे विरग्नसुदक्षस्ववेताय नव्यासे घृतप्रादेको बृहदादे विस्पृशाद्युमद्युभात् भरतेभ्यः शुचेः त्वामग्ने अङ्गेरसो गुहाहितमण्डविन्दन् शुश्रियाणं वने वने सजायसे मध्यमानः सह महत्त्वामाह सहसस्पुत्रमङ्गिरः सखाय संवत्सम्यञ्चमिषग्नस्त्वमञ्चाग्नये
परिशिष्टाय क्षिते नामोऽर्जुनत्रे सहस्वते सज्ञ समेत्य वसवृषन्नग्न विश्वान्यर्य निलस्पदे समेध्यसे स नो वसोऽन्याभर त्वामग्ने हविष्मं त्वादेवं मर्ता स एलते मन्ये त्वा जातवेदसज्ञ स हव्यावक्ष्यानुषक् त्वाञ्चत्रश्रवस्तमहवं देविक्षुजन्तवाः शोचिष्के शम्बरप्रियोऽग्ने हव्यायवो ह्लवे हेनावो अग्निर्नमसोऽर्जुनपादमाहुवे प्रियञ्च तिष्ठमरदिग्स्वध्वरं विश्वस्य दूतममृतम् विश्वस्य दूतममृतं विश्वस्य दूतममृतम् स योजते अरुषा विश्वभोजसा सदोद्रवत्स्वाहुतः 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 सुब्रह्मा यज्ञशुषमेव शोणां देवग्नराधो जनानाम् अग्नवाजस्य गोमात ईशानः सहसो यः अस्मद्देह जातवेदो महेश्रवः स ये धानो वसुष्कविरग्निरेलेण्यो गिराम् एवदस्मभ्यं पूर्वने गदेदेः क्षपोराजन्नुतत्मनाग्नवस्तोरुतोषसः सदिग्मजम्भरक्षसोदः प्रते भद्रो नो अग्निराहोतो भद्राराते सो भगभद्रो अध्वरः भद्रा उत प्रशस्तयः भद्रा उत प्रशस्तयो भद्रह्मणक्रनुष्ववृत्रतोर्ये एनासमत्सो सासः एनासमत्सो सासहो वस्थिरातनुहि भोरिशर्धताम् अनेमात अभिष्टभिः अग्नन्तं मन्ये यो वसुरस्तय्यन्ते धेनवः अस्तमर्वन्त आशवस्तन्नित्यासो वाजिनैषज्ञ स्तोतृभ्याभरा सो अग्निर्यो वसुगृणे संयमायन्ते धेनवः समर्वन्तो रघुद्रुवसज्ञसो जाता ससोरय इषज्ञस्तोतृभ्याभरा उभयसुश्चन्द्रसर्पेषो दर्वेश्वरेष आसने उतो नवत्पोपूर्व्या उक्थेषु शवसस्पतैषज्ञ स्तोतृभ्याभरा अग्नेतमद्या स्वन्नस्त्वमे क्रतुन्न भद्रज्ञहृदि स्पृशम् ृद्ध्यामातवोहेः अधा ह्यग्ने कृतो भद्रस्य दक्षस्य साधोः रतेर्रतस्य बृहतो बभूथ ये भर्नो अर्कैर्भवानो अर्वां स्वर्णज्योतेः अग्ने विश्वेभ्यः सुमना अनेकैः अग्नज्ञहोतारं मन्येदास्वं तम्बशज्ञ सोनज्ञ सहसो जातवेदसं व्यप्यन्न जातवेदसं य ऊर्ध्वया स्वध्वरो देवो देवाच्याकृपां घृतस्य विभ्राष्ट्यमनोवष्ट्यशोचषा जुक्मानस्य सर्पिषाः अग्ने त्वन्न अन्ताम उत त्राता शिवो भावावरुध्याः वसोरग्निर्वसोश्रवा अच्छानक्षेद्युमत्तामग्रयिन्दाः तं त्वाशोचेष्ठदे दिवः सोम्नाय नो न मे महे सखिभ्यः येन ऋषायस्तपसा सत्रमाय निन्दाना अग्नज्ञस्वाराभरन्दः तस्मिन्नहन् दधेनाघे अग्नेयमाहुर्मणवस्तेर्नभार्यम् तं पत्नेभिरणो गच्छेम देवाः पुत्रैर्भ्रातृभिरुतवा हिरण्यैः नागं गृभ्राणा सुकृतस्य लोके धृतीये पृष्ठे अधिरोचने दिवः वाचो मध्यमरुहद्भुरण्युरयमग्ने सत्पादिश्चेकेतानः पृष्ठे पृथिव्यानिः तोदवेद्यो ददधस्पद कृणुताञ्य प्रतन्यवः अयमग्निर्वेरतामो वयोधा सहस्रयो योदतामप्रयुज्यन्
बिभ्राजमानशरीरस्य मध्य उपप्रयाय दिव्यानि धामान् सम्प्रत्यावद्धमुपसम्प्रयाताग्ने पथो देवयानान् कृणोध्वम् पुनः कृण्वाणा पितरायुवानान् वाताग्नसे त्वयदन्तो मेतम् उद्बध्य स्वाग्ने प्रते जागृहे त्वमिष्टापूर्ते सज्ञसृजधामयञ्च अस्मिन् सधस्थे अध्युत्तरस्मिन् विश्वे देवा यजमानश्च सेदता येन वहसि सहस्रं येनाग्ना सर्ववेदसम् येनेमै यज्ञन्नोनय स्वर्देवेषु गन्तवे प्रस्तरेण परिधिना सृजा वेद्या च बर्हिषा मै यज्ञन्नोनय स्वर्देवेषु गन्तवे अयन्ते यो नृत्ययो यतो जातो अरोजथाः तञ्जानन्नग्न आरोहाधानो वर्धयारयम् तपश्च तपस्यश्च शैशिरार्तो अग्नेरन्दश्लेषोऽसे कल्पे धान्या वा पृथिवे कल्पं दामापौषधय कल्पं दामग्नयः पृथङ् ज्येष्ठ्याय सौव्राताः ये अग्नयः समानसोऽन्तराद्या वा पृथिवे इमे शैशिरार्तो अभिकल्पमाना इन्द्रामिव देवा अभिसंवे संदतया देवतायोऽङ्गिरस्व ध्रुवे से दतम् परमेष्ठे त्वा साधयतु दिवस्पृष्ठे ज्योतिष्मते विश्वस्मै प्राणाय पानाय यानाय विश्वं ज्योतिर्यच्छा सूर्यस्तेऽधिपतिस्तया देवतायाङ्गिरस्वध्रुवासेदा लोकं प्रणच्छद्रं प्रणाथो सेदध्रुवात्वम् इन्द्राग्ने त्वा बृहस्पतिरश्मिन् योनाशेषदन् ता अस्य सोददोहसस्वमग्नश्रेणन्ते पृष्णयः जन्मं देवानां विसस्त्रष्वारो जने दिवः इन्द्रं विश्वावेवर्धन् समुद्रव्याच सङ्गिरः रथेदामग्नारथेनां वाजानाज्ञासत्पादिं पतिम् प्राथदश्वो नयवसे विष्यन्यदामः संवराणाद्यस्तात् आदस्य वातो अणोवाते सोचरधस्मते व्रजानं कृष्णमस्ते आयोष्वासदने साधयाम्यवतच्छायायाज्ञ समुद्रस्य हृदये रश्मेवतेऽम्भास्वादे मायान्याम्भास्य पृथिवी पूर्वन्तरिक्षम् परमेष्ठे त्वा साधयतु दिवस्पृष्ठे व्यचस्वते प्रथस्वते दिवं यच्छ दिवं रग्नाः दिवं माहिज्ञासेः विश्वस्मै प्राणाय पानाय व्यानाय दानाय प्रतिष्ठाय चरित्राय सूर्यस्त्वाभिपातु मह्या स्वस्त्या छर्दिषा सन्तामेन तया देवताङ्गिरस्वध्रुवासे दा ध्रुवे से ददम् लोकं प्रणता अस्येन्द्रं विश्वाः नमस्ते रुद्रमण्यव उतो दैषवे नमः बाहुभ्याः मुदते नमः याते रुद्रशिवा तनोरघोरापापकाशिने तया नस्तन्वासन्दामयागिरे सन्दाभिजातसे यामिषङ्गिरिसन्दाहस्ते बिभर्ष्यस्तावे शिवाङ्गेरित्रताङ्कोरुमाहिज्ञासे परोषं जगत् शिवेन वचसा त्वागिरिशाच्चाः वदामसि यथा न सर्वमिज्जगत् यक्ष्मज्ञसुमना असत् अध्यावोचदधिवक्ता प्रथमो देव्योऽभिषक् अहेज्ञश्च सर्वान् जम्भयन् सर्वास्तयातु धान्योधरा च परासुवा असौ व्यस्ताम्र अरुणवत बभ्रस्व मङ्गलाः हे चैनज्ञा रुद्रा अभितो दिक्षुश्रुता सहस्रशो वेषा द्वेहेलयेमहे असव्यो वसर्पाति नीलग्रीवो विलोहितः
उदयनं गोपादृष्टन्नदृष्टन्दहार्यस्य दृष्टो मृळयातिना नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेलुषे अथो य अस्य सत्त्वानोऽहं तेभ्यो करन्नमाः प्रमुञ्च धन्वानस्त्वमुभयोरार्त्न्योर्जां याश्च ते हस्तकिषवपराता भागवो वपा तेजं धनोक्कवर्धिनो विशल्यो बाणावां उत अनेसन्नस्य यायिषव आभुरस्य निषङ्गतिः परे ते धन्वानो हेतिरश्मान् रणक्तु विश्वताः अथो य एषोऽध्यस्तभारे अस्मन्निधे इदं याते हेतिर्मे भुष्टमहस्ते बभूव ते धनोः तयास्मान् विश्वतस्त्वमायक्ष्मया परे भुजा अवदत्य धनुष्टज्ञसहस्राक्षसुते शुधे निशेर्यशल्यानां मुखाशिवो न सुमना भवा नमस्तायोधायानादुदाय धृष्णवे भाभ्यामुदते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भगं मान उक्षन्तमुतमान उक्षितं मानो वधे पितरं मोदमातरं मानप्रिया तन्वो रुद्ररेरिषः मानस्तोकेतनाय मान आयोषिमानो गोषुमानो अश्वे सुरेरिषः मानो वीरान् रुद्रभामिनो वधेर्हविष्मन्तः सदमित्वा हवामहे नमो हिरण्यमाघवे सेनान्यदिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमः नमः षष्पिञ्जराय त्वषे मते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमः नमो बभ्रोषाय व्याधिनां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमः नमो रुद्राय ददायिने क्षेत्राणां पतये नमो नमः सूतायाहं देवनानां पतये नमः नमो रोहिताय स्थपतय वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमः नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय कृन्दयते पत्येनां पतये नमः नमः कृष्णाय दाय धावते सत्त्वानां पतये नमो नमः सह मानायिनीं व्याधिनेनां पतये नमः नमः ककुभाय निषङ्गिनस्तेनानां पतये नमो नमो निचरवे परिचरायारण्यानां पतये नमः नमो वञ्चते परिवञ्चते स्तायोनां पतये नमो नमो निषङ्गिन विशुद्धिमते तस्काराणां पतये नमः नमः सृगायिभ्यो जिघाग्यासद्भ्यो मुष्णतां पतये नमो नमः सिमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नमः उष्णेषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः युषमद्भ्यो धन्वायिभ्यश्च वो नमः नमः धन्वानेभ्यः प्रतिदुधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो सद्भ्यश्च वो नमः नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपभ्यो जाग्रद्भ्यश्च वो नमः नमः शयानेभ्य आशेनेभ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमः नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः श्वेभ्यो श्वापतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः नमो गणाभ्यस्त्रिघ्नहतेभ्यश्च वो नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमः नमो कृत्साभ्यो कृत्सापतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथेभ्यो अरथेभ्यश्च वो नमः नमः क्षत्रेभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः
नमो निषादेभ्यः पुञ्जिष्टेभ्यश्च वो नमो नमश्वनेभ्यो मृगयेभ्यश्च वो नमः नमश्वभ्यश्वपादिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शुभविष्टाय च नमो मेघ्लोष्टामाय च सोमते च नमो ह्रस्वाय च वामणाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च सवृद्धे च नमो गिर्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्र्याय च शेभ्याय च नमः ऊर्म्याय च वष्पन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च गणेष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च बगल्भाय च नमो जघन्याय च बुद्ध्न्याय च नमः शोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय च वशान्याय च नमः उर्वर्याय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुषेणाय च सुराधाय च नमः शोराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरोधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृशाय च नमो निषङ्गिने च शुद्धिमते च नमस्ते क्षणवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नेप्याय च नमः कुल्याय च रस्याय च नमो नादेयाय च वैशन्ताय च नमः कोप्याय च भट्याय च नमः येध्याय च दप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ष्याय च वर्ष्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च रुणाय च नमः शङ्गवे च पशुपताय च नमः उग्राय च भीमाय च नमो अग्रवधाय च दूरवधाय च नमो हन्द्र च हनेयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवधराय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तेध्याय च कोल्याय च नमः सृष्ट्याय च फेन्याय च नमः सिगत्याय च प्रभाक्याय च नमः कृज्ञशिलाय च क्षयणाय च नमः कपर्दिने च बुलस्तिने च नमः हिरण्याय च प्रपथ्याय च नमो वृज्याय च गोष्ट्याय च नमः तल्प्याय च गेह्याय च नमो हृद्याय च निवेश्याय च नमः काट्याय च गह्वरेष्ठाय च नमः सुष्ट्याय च हरित्याय च नमः पाग्ञसव्याय च रजस्याय च नमो लोप्याय च लप्याय च नमो ऊर्व्याय च सौर्व्याय च नमः पर्णाय च पर्णशदाय च नमः उद्गुरमाहानाय च भिघ्नते च नमः आखिदते च प्रखिदते च नमः ईशकृद्भ्यो धनुष्कृद्भ्यश्च वो नमः नमो वह्किरिकेभ्यो देवानाज्ञहृदायेभ्यो नमो विजन्वत्केभ्यो नमो वीक्षिणत्केभ्यो नमः अनर्हतेभ्यः द्रापे अन्धसस्पदे दरिद्रनीललोहिता आसां प्रजानाः मेषां पशूनां भेर्मोरोङ्मोचनः किञ्चनामामते हिमा रुद्राय तवसे कपर्दिने क्षयद्वेराय प्रभारामहे मतेः यथा समसद्विपदे चतुष्पदे विश्वं मुष्टङ्ग्रामे अस्मन्नानातुरं याते रुद्रशिवातनो शिवा विश्वाः भेषजे शिवरथस्य भेषजे तया नो मृळजीवसे परेण हेते रुद्रस्य वृद्ध्यात् परित्वेषस्य दुर्मतिर्महि गात् अवस्थिरामघवद्भ्यस्तनुष्वमेघ्यस्तोगायतनायाय मृळा मेलोष्टमशिवातमशिवो न सुमना भवा परमे वृक्षायो धन्यदाय कृत्यं मसा नाचारपिना कम्ब्यभ्रदागाहे
वृष्टिके रुद्रविलोहित नमस्ते अस्तु भगवः नमस्ते सहस्रज्ञ हेतयोन्यमस्मन्निवा बन्धुताः सहस्राणि सहस्रशो बाह्वोस्तव हेतयाः तासामीशा नो भगवत्पराचेनामुखा कृधि असङ्ख्याता सहस्राणि ये रुद्रातिभूम्यां तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि अस्मिन्माहत्यार्णवेन्तरिक्षे भवाधि तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाशतिकण्ठादिवज्ञ रुद्रा उपश्रुताः तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाशतिकण्ठाः सर्वाध्यक्षामाचराः तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि ये वृक्षेषु षष्पिञ्जरा नीलग्रीवाविलोहिताः तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि ये भूतानामधिपतयो विशिखाशक्कपर्दिनाः तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि ये पथां पाध्यरक्षिणा ऐलभृताः तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि ये तीर्थानि प्रचरन्ति शृगाहस्तानि शङ्किनाः तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि येन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि एतावन्तश्च भूयाज्ञसस्तदिशो रुद्रावेतस्थिरे तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो ये दिवि येषां वर्षमिषावः तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशो देचेर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु ते यन्विष्मोयश्च नो द्वेष्टितमेषाञ्जम्भे दध्मः नमोऽस्तु रुद्रेभ्यो येऽन्तरिक्षे येषां वातैषावः तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशो देचेर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु ते यन्विष्मोयश्च नो द्वेष्टितमेषाञ्जम्भे दध्मः नमोऽस्तु रुद्रेभ्यो य पृथिव्यां येषामन्नमिषावः तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशो देचेर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मृळयन्तु तेनो वन्तु ते यन्विष्मोयश्च नो द्वेष्टितमेषाञ्जम्भे दध्मः मृषत् दृशे ददृशे नक्तया चित् अरूक्षितं दृशे एति रूपे अन्नं सह एन अनीकेन सुविदत्र इति सुविदत्रः अस्मे इति यष्टा देवान् आयजिष्ठ इत्यायजिष्ठः स्वस्ति अदब्धः गोपा इति गोपाः उतानः परस्प इति परः पाः अग्ने द्युमदिति द्युमत् उत रेवत् दिदिः स्वस्ति नः दिवः अग्ने पृथिव्याः विश्वायुरिति विश्वा आयुः धेहि यजथा या देवा यत् सीमहि दिवि जातेति दिवि जाता प्रशस्तमिति प्रशस्तं तत् अस्मासु द्रविणं धेहि चित्रं यथा आहोतः मनुषः देवतातेति देवताता यज्ञेभिः सूनो इति सहसः यजासि एवा नः अद्य समना समानान् उशन् अग्ने उशतः यक्षि देवान् अग्निम् ईडे पुरोहितमिति पुरोहितं यज्ञस्य देवं ऋत्विजं होतारं रत्नधातममिति रत्नधातमं वृषा सोमाद्युमानिति द्युमान् असि वृषा देवा वृषव्रत इति वृषा व्रतः वृषा धर्माणि दधिषे सान्तपना इति सान्तपनाः इदं हविः मरुतः तत् जुजुष्टना युष्माक ऊती ऋषादस इति ऋषा अदसः यः नः मर्तः वसवः दुरुहृणायुरिति दुःहृणायुः तिरः सत्यानि मरुतः जिघागुंसात् द्रुहः पाशं प्रतीति सः मुचीष्टा तपिष्ठेन तपसा हन्तन तं संवत्सरीना इति संवत्सरीना आह मरुतः स्वर्गा इति सु अर्काः उरुक्षया इत्युरुक्षया आह सगणा इति सागणाः मानुषेषु ते अस्मत् पाशान् प्रेति मुञ्चन्तु अगंहसः सान्तपना इति सान्तपनाः मदिराः मादयिष्णवः
पिप्रीहि देवान् उशतः यविष्ठ विद्वान् ऋतून् ऋतुपत इत्युर्तुपते यजा इह ये दैव्याः ऋत्विजः तेभिः अग्ने त्वं होतॄणाम् असि आयजिष्ठ इत्यायजिष्ठः अग्ने यत् अद्य विषः अध्वरस्य होतः पावका शोचे एवेः त्वं हि यज्वा ऋता यजासि महिना वीति यत् भूः हव्या वहाय विष्ठाया ते अद्य अग्निना रयिम् अश्न्यवत् पोषम् एव दिवे दिव इति दिवे दिवे यशसं वीरवत्तममिति वीरवत् तमम् गयस्फान इति गया स्फानः अमीवहेत्यमीवः वसुविदिति वसुवित् पुष्टिवर्धन इति पुष्टिवर्धनः सुमित्र इति सुमित्रः सोमानः भव गृहमेधास इति गृहमेधासः एति गता मरुतः मा अपेति भूतना प्रमुञ्चन्त इति प्रमुञ्चन्तः नः अगंहसः पूर्वीभिः हि ददाशिमा शरद्भिरिति शरद्भिः मरुतः वयं महोभिरिति महःभिः चर्षणीना प्रेति बुद्धिया ईरते एवः महागंसि प्रेति नामानि प्रयज्यव इति प्रायज्यवः तिरध्वं सहस्रियं दम्यं भागम् एतं गृहमेधीयमिति गृहमेधीयं मरुतः जुषध्वम् उपेति यम् एति युवतिः सुदक्षमिति सुदक्षम् दोषावस्तोः हविष्मति घृताची उपेति स्वा एनम् अरमतिः वसूयुरिति वसूयुः इमो इति अग्ने वीततमानीति वीततमानि हव्या अजस्रः वक्षि देवतातिमिति देवतातिम् अच्छा प्रतीति नः ई प्रतीति नः ई सुरभीनि वियन्तु क्रीडं वः शर्धः मारुतम् अनर्वाणम् रथे शुभमिति रथे शुभम् कण्वा आह अभिप्रेति गायत अत्यासः न ये मरुतः स्वञ्चः यक्षदृश इति यक्षादृशः न शुभयन्त मर्या आह ते हर्म्येष्ठा इति हर्म्ये स्थाः शिशवः न शुभ्राः वत्सासः न प्रक्रीडिन इति प्रक्रीडिनः पयोधा इति पयः धाः प्रेति एषा अज्मेषु विधुरा इव रेजते भूमिः यामेषु यत् ह युञ्जते शुभे ते क्रीडयः धुनयः भ्राजदृष्टज इति भ्राजदृष्टज इति भ्राजत् दृष्टयः स्वयं महित्वमिति महीत्वं पनयन्त धूतयः उपह्वरेष्वित्युपह्वरेषु यत् अचिध्वं ययिं वयः इव मरुतः केन चित् पथा श्चोतन्ति कोशा आह उपेति वहारथेषु एति घृतम् उक्षत मधुवर्णमिति मधुवर्णम् अर्चते अग्निमग्निमित्यग्निम् अग्निम् हवीमभिरिति हवीमाभिः सदा आहवन्त विष्पतिम् हव्यवाहमिति हव्यावाहम् पुरुप्रियमिति पुरुप्रियं तं हि शश्वन्तः ईडते सृचा देवं घृतश्च्युतेति घृताश्च्युता अग्निं हव्याय वोढवे इन्द्र अग्नि इति इन्द्र अग्नि रोचना दिवः श्न्यथत् वृत्रम् इन्द्रं वः विश्वतः परीति इन्द्रं नरः विश्वकर्मन्निति विश्वकर्मन् हविषा वावृधानः विश्वकर्मन्निति विश्वकर्मन् हविषा वर्धनेन रश्मिः असीक्षयाय त्वा अक्षयं जिन्वा प्रेतिरिति प्राइतिः असि धर्माय त्वा अधर्मं जिन्वा अन्वितिरित्यनु इतिः असि दिवे त्वा अदिवं जिन्वा सन्धिरिति संधिः असि अन्तरिक्षाय त्वा अन्तरिक्षं जिन्वा प्रतिधिरिति प्रतिधिः असि पृथिव्यै त्वा अपृथिवीं जिन्वा विष्टम्भ इति विस्तम्भः असि वृष्ट्यै त्वा अवृष्टिं जिन्वा प्रवेति प्रावा असि अह्ने त्वा अहः जिन्वा
ಅನುವೇತ್ಯನುವಾ ಅಸಿ ರಾತ್ರಿಯೈ ತ್ವಾ ರಾತ್ರಿಂ ಜಿನ್ವಾ ಉಷಿಕ್ ಅಸಿ ವಸುಭ್ಯ ಇತಿ ವಸುಭ್ಯಃ ತ್ವಾ ವಸೂನ್ ಜಿನ್ವಾ ಪ್ರಕೇತ ಇತಿ ಪ್ರಾಕೇತಃ ಅಸಿ ರುದ್ರೇಭ್ಯಃ ತ್ವಾ ರುದ್ರಾನ್ ಜಿನ್ವಾ ಸುದೀತಿರಿತಿ ಸುದೀತಿಃ ಅಸಿ ಆದಿತ್ಯೇಭ್ಯಃ ತ್ವಾ ಆದಿತ್ಯಾನ್ ಜಿನ್ವಾ ಓಜಃ ಅಸಿ ಪಿತೃಭ್ಯ ಇತಿ ಪಿತೃಭ್ಯಃ ತ್ವಾ ಪಿತॄನ್ ಜಿನ್ವಾ ತಂತುಃ ಅಸಿ ಪ್ರಜಾಭ್ಯ ಇತಿ ಪ್ರಾಜಾಭ್ಯಃ ತ್ವಾ ಪ್ರಜಾ ಇತಿ ಪ್ರಾಜಾಃ ಜಿನ್ವಾ ಪೃತನಾಶಾಟ್ ಅಸಿ ಪಶುಭ್ಯ ಇತಿ ಪಶುಭ್ಯಃ ತ್ವಾ ಪಶೂನ್ ಜಿನ್ವಾ ರೇವತ್ ಅಸಿ ಓಷಧೀಭ್ಯ ಇತ್ಯೋಷಧೀಭ್ಯಃ ತ್ವಾ ಓಷಧೀಃ ಜಿನ್ವಾ ಅಭಿಜಿದಿತ್ಯಭಿಜಿತ್ ಅಸಿ ಯುಕ್ತಗ್ರಾವೇತಿ ಯುಕ್ತಗ್ರಾವಾ ಇಂದ್ರಾಯ ತ್ವಾ ಇಂದ್ರಂ ಜಿನ್ವಾ ಅಧಿಪತಿರಿತ್ಯಧಿಪತಿಃ ಅಸಿ ಪ್ರಾಣಾಯೇತಿ ಪ್ರಾಣಾಯ ತ್ವಾ ಪ್ರಾಣಮಿತಿ ಪ್ರಾಣಂ ಜಿನ್ವಾ ಯಂತ ಅಸಿ ಅಪಾನಾಯೇತ್ಯಪಾನಾಯ ತ್ವಾ ಅಪಾನಮಿತ್ಯಪಾನಂ ಜಿನ್ವಾ ಸಗಂ ಸರ್ಪ ಇತಿ ಸಂಸರ್ಪಃ ಅಸಿ ಚಕ್ಷುಷೇ ತ್ವಾ ಚಕ್ಷುಃ ಜಿನ್ವಾ ವಯೋಧಾ ಇತಿ ವಯಃ ಧಾಃ ಅಸಿ ಶ್ರೋತ್ರಾಯ ತ್ವಾ ಶ್ರೋತ್ರಂ ಜಿನ್ವಾ ತ್ರಿವೃದಿತಿ ತ್ರಿವೃತ್ ಅಸಿ ಪ್ರವೃದಿತಿ ಪ್ರವೃತ್ ಅಸಿ ಸಂವೃದಿತಿ ಸಂವೃತ್ ಅಸಿ ಬಿವೃದಿತಿ ವಿವೃತ್ ಅಸಿ ಸಗಂ ರೋಹ ಇತಿ ಸಂರೋಹಃ ಅಸಿ ನೀರೋಹ ಇತಿ ನಿಹಿರೋಹಃ ಅಸಿ ಪ್ರರೋಹ ಇತಿ ಪ್ರಾರೋಹಃ ಅಸಿ ಅನುರೋಹ ಇತ್ಯನುರೋಹಃ ಅಸಿ ವಸುಕಃ ಅಸಿ ವೇಷಶ್ರಿರಿತಿ ವೇಷ ಶ್ರೀಃ ಅಸಿ ವಸ್ಯಷ್ಟಿಃ ಅಸಿ राज्ञी असि प्राची दिक् वसवः ते देवाः अधिपतय इत्यधिपतयः अग्निः हेतीनां प्रतिधर्तेति प्रतिधर्ता त्रिवृदिति त्रिवृत् त्वा स्तोमः पृथिव्यां श्रयतु आज्यम् उक्थम् अव्यथयत् स्तब्धातु रथन्तरमिति रथं तरम् सामा प्रतिष्ठित्या इति प्रतिष्ठित्यै विराडिति विराट् असि दक्षिणादिक् रुद्राः ते देवाः अधिपतय इत्यधिपतयः इन्द्रः हेतीनां प्रतिधर्तेति प्रतिधर्ता पञ्चदश इति पञ्चादशः त्वा स्तोमः पृथिव्यां श्रयतो प्रउगम् उक्थम् अव्यथयत् स्तब्धातो बृहत् सामा प्रतिष्ठित्या इति प्रतिष्ठित्यै सम्राडिति सम्राट् असि प्रतीचि दिक् आदित्याः ते देवाः अधिपतय इत्यधिपतयः सोमः हेतीनां प्रतिधर्तेति प्रतिधर्ता सप्तदश इति सप्तादशः त्वा स्तोमः पृथिव्यां श्रियतो मरुत्वतीयम् उक्थम् अव्यथयत् स्तब्धातो ಪದ್ಮಾವತಿಯೈ ನಮಃ. ತಿರುಚಾನೂರು ಕ್ಷೇತ್ರದ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದ ಭಾಗವಾಗಿ ಪ್ರಧಾನವಾದಂತಹ ಮಾಂಗಲ್ಯ ಪೂಜಾ ವಿಧಿಯನ್ನು ಇದೀಗ ನಿರ್ವಹಿಸುತ್ತಿದ್ದಾರೆ. ಮಂಗಲ ದೇವತೆ ಸಮಸ್ತ ಲೋಕಕ್ಕೂ ಶುಭವನ್ನು ನಿರಂತರವಾಗಿ ಒದಗಿಸಿಕೊಡುವಂಥವಳು. ಆ ಮಂಗಳ ದೇವತೆಯನ್ನು ಆಹ್ವಾನಿಸಿ ಪೂಜಿಸುವಂತಹ ಸಂದರ್ಭವನ್ನೇ ಸಂದರ್ಭದಲ್ಲಿ ವೀಕ್ಷಿಸುತ್ತಿದ್ದೀರಿ. ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದ ಅತ್ಯಂತ ಮುಖ್ಯವಾದಂತಹ ಘಟ್ಟ ಇದು. ಮಾಂಗಲ್ಯ ಧಾರಣೆಗೆ ಸಂಬಂಧಪಟ್ಟಂತಹ ವಿಧಿವಿಧಾನಗಳನ್ನು ನಿರ್ವಹಿಸುವಂತಹ ಸಂದರ್ಭವಾಗಿದೆ. ಪರಮಾತ್ಮನು ತನ್ನ ಕರಕಮಲಗಳಿಂದ ಪದ್ಮಾವತಿ ದೇವಿಯ ಕಂಠದಲ್ಲಿ ಅಲಂಕರಿಸುವಂತಹ ಈ ಮಾಂಗಲ್ಯವನ್ನು ಮೊದಲು ಪೂಜಿಸಲಾಗುತ್ತದೆ. ವಿವಿಧ ದೇವತೆಗಳ ಆಹ್ವಾನದ ಮೂಲಕ ಅದಕ್ಕೊಂದು ವಿಶೇಷವಾದಂತಹ ಪ್ರಾಧಾನ್ಯತೆಯನ್ನು ತಂದುಕೊಡಲಾಗುತ್ತದೆ. ಈ ಮಹತ್ವಪೂರ್ಣವಾದಂತಹ ಒಂದು ಪ್ರಕ್ರಿಯೆಯನ್ನು ತಾವು ಈ ಸಂದರ್ಭದಲ್ಲಿ ವೀಕ್ಷಿಸುತ್ತಿದ್ದೀರಿ. ಶುಭಕರವಾದಂತಹ ಒಂದು ಈ ವೈಭವವನ್ನು ವೀಕ್ಷಿಸುತ್ತಾ ಸರ್ವ ವಿಧವಾದಂತಹ ವಿಧಿವಿಧಾನಗಳನ್ನು ವೀಕ್ಷಿಸುತ್ತಾ ಅಖಂಡವಾದಂತಹ ವೈಭವವನ್ನು ಭಕ್ತ ಜನರಿಗೆ ಕೊಡಿಸುವಂತಹ ಪ್ರಯತ್ನ
ಭಕ್ತಜನರೆಲ್ಲರೂ ಭಕ್ತಿ ಶ್ರದ್ಧೆಗಳಿಂದ ಈ ಕಲ್ಯಾಣೋತ್ಸವದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುತ್ತಿದ್ದಾರೆ. ಭಗವಂತನ ಮೇಲಿರುವಂತಹ ಭಕ್ತಿಯೇ ಎಲ್ಲ ವಿಧವಾದಂತಹ ಶುಭಗಳನ್ನು ಒದಗಿಸಿಕೊಡುತ್ತದೆ. ಪರಮಾತ್ಮನ ಜೊತೆಗಿನ ಸಂಬಂಧ ಕೇವಲ ಭಕ್ತಿ ಎನ್ನುವಂತಹ ಸಂಬಂಧವನ್ನು ಬಿಟ್ಟರೆ ಇನ್ಯಾವ ವಿಧವಾದಂತಹ ಸಂಬಂಧವೂ ಕೂಡ ಭಗವಂತನನ್ನು ಸೇರಲಾರದು. ಲೋಕದಲ್ಲಿ ನಾವು ವ್ಯವಹಾರಕ್ಕಾಗಿ ಇಟ್ಟುಕೊಂಡಂತಹ ಹಣ, ಅಧಿಕಾರ ಯಾವುದೂ ಕೂಡ ಅದು ಪರಮಾತ್ಮನಲ್ಲಿ ಉಪಯೋಗಕ್ಕೆ ಬರುವಂಥವುಗಳಲ್ಲ. ಆದ್ದರಿಂದಾಗಿ ಆ ಪರಮಾತ್ಮನ ದಿವ್ಯವಾದಂತಹ ಅನುಗ್ರಹವನ್ನು ಪಡೆಯುವಂತಹ ಎಲ್ಲ ಭಕ್ತರು ಕೂಡ ಆ ಭಕ್ತಿ ಎನ್ನುವಂತಹ ಒಂದು ಮಹತ್ವಪೂರ್ಣವಾದ ವಸ್ತುವಿನಿಂದ ಮಾತ್ರವೇ ಪರಮಾತ್ಮನನ್ನು ಸಾಧಿಸಲು ಸಾಧ್ಯ ಎನ್ನುವುದನ್ನು ತಿಳಿಯಪಡಿಸುತ್ತಾ ಮಾಂಗಲ್ಯ ಧಾರಣೆ ಜ್ಞಾನಂ ವಿಜ್ಞಾನಂ ಪ್ರಜ್ಞಾನಂ ಜಾನದಭಿಜಾನತ್ ಸಂಕಲ್ಪಮಾನಂ ಪ್ರಕಲ್ಪಮಾನಮುಪಕಲ್ಪಮಾನಮುಪಕ್ಲುಪ್ತಂ ಕ್ಲುಪ್ತಂ ಶ್ರೇಯೋ ವಸೀಯ ಆಯತ್ ಸಂಭೂತಂ ಭೂತಂ ಚಿತ್ರಃ ಕೇತುಃ ಪ್ರಭಾನಾಭಾನ್ ಸಂಭಾನ್ ಜ್ಯೋತಿಷ್ಮಾಗಿಸ್ತೇಜಸ್ವಾನಾತಪಗ್ಸ್ತಪನ್ನಭಿತಪನ್ ರೋಚನೋ ರೋಚಮಾನಃ ಶೋಭನಃ ಶೋಭಮಾನಃ ಕಲ್ಯಾಣಃ. అవధరించగదయ్య అన్ని రసములు నీవు దివురుచునవ్వెనిరే తేనెమో విరసము. అవధరించగదయ్య అన్ని రసములు నీవు దివురుచునవ్వెనిరే తేనెమో విరసము. చక్కదనాన శృంగార రసము వెలయ బొమజంకెనల వీర రసము. చెలియ చక్కదనాన శృంగార రసము వెలయ బొమజంకెనల వీర రసము. కలయురతి కాంక్షలను కరుణారసము. కలయు రతి కాంక్షలను కరుణారసము. అలరుమై పులకలను అద్భుత రసం. అవధరించగదయ్య అన్ని రసములు నీవు దివురుచునవ్వెనిరే.
जनक च सहजन्येति सहजन्या च अप्सरसौ दङ्क्ष्णवः पशवः हेतिः पौरुषेयः वधः प्रहेतिरिति प्रहेतिः अयं पश्चात् विश्वव्यच इति विश्वाव्यचः तस्य रथप्रोत इति रथप्रोतः च असमरथ इत्यसमरथः च सेनानि ग्रामण्यापिति सेनानि ग्रामण्यौ प्रम्लोचन्तीति प्रम्लोचन्ति च अनुम्लोचन्तीत्यनुम्लोचन्ति च अप्सरसौ सर्पाः हेतिः व्याघ्राः प्रहेतिरिति प्रहेतिः अयम् उत्तरादित्युत्तरात् संयद्वसुरिति संयत् वसुः तस्य सेनजिदिति सेनाजित् च सुषेण इति सुसेनः च सेनानि ग्रामण्यापिति सेनानि ग्रामण्यौ विश्वाची च घृताची च अप्सरसौ सर्पा आपः हेतिः वातः प्रहेतिरिति प्रहेतिः अयम् उपरि अर्वाग्वसुरित्यर्वाक् वसुः तस्य तार्क्ष्यः च अरिष्टनेमिरित्यरिष्टा नेमिः च सेनानि ग्रामण्यापिति सेनानि ग्रामण्यौ उर्वशी च पूर्वचित्तिरिति पूर्वचित्तिः च अप्सरसौ विद्युदिति विद्युत् हेतिः अवस्फूर्जन्नित्यवस्फूर्जन् प्रहेतिरिति प्रहेतिः तेभ्यः नमः ते नः मृडयन्तु ते यं विश्व ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा
ఓ